श्री भगवान पार्श्वनाथ स्तोत्र। तमालनीलै सधनुस्तडिद्गुणैः प्रकीर्ण भीमा शनिवायुवृष्टिभिः बलाहकैर्वैरिवशैरुपद्रतो महामनायो न च चालयोगतः। बृहत्फणामण्डलमण्डपेन यः स्फुरत्तडित्पिङ्गरुचोऽपि सर्गिणं जुगुः नागो धरणोधराधरं विरागसन्ध्यातडिदम्बुदो यथा। स्वयोगनिस्त्रिश निशातधारया निशातयो दुर्जयमोहविद्विषम् आवापदार्हन्त्यमचिन्त्यमद्भुतं त्रिलोकपूजातिशयास्पदं पदं यमीश्वरं वीक्ष्य विधूतकल्मषं तपोधनास्तेऽपि तथा बभूषवः। वनौकशः स्वश्रमवन्द्यबुद्धयः यमोपदेशं शरणं प्रपेदिरे। स सत्यविद्या तपसां प्रणायकः समग्रधीरुग्रकुलाम्बुरांशुमान् मया सदा पार्श्वजिनः प्रणम्यते विलीनमित्यापतदृष्टिविभ्रमः।